बस नमः शिवाय बोलते रहेंगे। जब मैं आपको संकेत करूंगा तब बेलपत्री बदलते रहना। जी। प्रारंभ करें। जी। जी। हरि ओम मा भूर्भुवः स्वः गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिशुभ्यगत्यनुष्टुपङ्क्त्या सह बृहतृष्णिः ककुसुजीभिः सम्यन्तु द्वादुपदा चतुष्पदा स्त्रीपदा चकटपदाः विच्छन्दा च छन्दाः सूचिभिः सम्यन्तु त्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमारिकयः सप्तदेव्याः पूर्वे खां पन्थामनुदृश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन्नो जज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिकान् ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीकिणो यज्ञे कृणवन्ति विदथे कुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्थायते सप्तभूता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुः यस्मिन् प्रतिष्ठता रथना भाविवाराः यस्मिन् चित्तगुं सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ॐ सुखारतिरश्वानिभजन्मनुख्यान्ने नीयते वीरसुग्रवाजिर इव हर्षतिसञ्जतजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओं मा भूर्भुवः स्वः निर्माल्यं विसृज्य पुनश्च गन्धाक्षतबिल्वपत्रं समर्पयामि शेषोपचारार्थे नमस्करोमि नमः शिवाय। हरि बेलपति बदल दीजिए। हाँ। हरि ओम मा भूर्भुवः स्वः सहस्रशीरिषा पुरुषः सहस्राक्षः सहस्रपादः स भूमिगुं सर्वतस्मृत्वा तत्शतशाङ्गुलं पुरुष एवेदगुं सर्वं च भूतं च भाव्यम् उदामृतत्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमादो जायांश पूरुकः पादोऽसि विश्वाभूतानि त्रिपादस्यामृतं दिवि गर्भाधूर्धौदैपुरुगः पादोषेहा भुवत्पुनः ततो विक्रामशासनानसने अभि ततो विराड जायत विराजो अधिपूरुगः स जातो अत्यरितदपश्चात् भूमिमथो पुरः तस्मादद्या सर्वभूतः संभृतं मृगराज्यं पशुस्ताचक्रे वायव्यानारण्याग्राम्याच्च ये तस्मादद्या सर्वभूतरिचः सामानि जतिरे चन्दागुंसि जतिरे तस्मादजायत जे केशो भयादतः गावो हजतिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रौषन् पुरुषं जातमुकृतः तेन देवा अयजन्त साध्यारिकय च जे जपुरुषं व्यदनुः कतिधाभ्य कल्पयन् मुखं किमस्यासि किं बाहु किमुरूपादाौ चेते ब्राह्मणो समुखं मासीद्बाहुराजन्यः कृतः ऊरु तदजवेश्यः प्रतिभाङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वाय च प्राणशमुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोर्द्यौः सम्वर्तत पद्भ्याम्भो मृदिशः श्रोत्रा तथा लूकानकल्पयन् यत्पुरुषेण हविहा देवा यज्ञवतन्वत वसन्तोषासीदाज्यङ्ग्रीक्विद्मः शरदभिः सप्तास्यासन् परिधयस्त्रिः सप्तसमितः कृताः देवा यज्ञजन्तन्वाना अवधनन् पुरुषं वसुम् जतनेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सजन्तेऽत्र पूर्वे साध्याः सन्ति देवाः अद्याः सम्भृतः पृथिवीरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभितद्रूपमेति तन्मर्तसदेव त्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः वन्दा विद्यति अनाय प्रजापति चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हतस्रुभुवनानि विश्वाजो देवेभ्यः तपतिजो देवानां पुरोहितः पूर्वोजो देवेभ्यो जातो नमो रुचाय ब्राह्मणे
रुचं ब्राह्मण जनयन्तो देवा अग्रे तद्ब्रुवन् जस्वैवं ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीशते लक्ष्मीश पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनौ व्यात्तम् कृष्णान्यखाणामो मयि खाण सर्वलोकं मयि खाण हरिः ओं मा भूर्भुवः स्वः निर्माल्यं विसृज्य पुनश्च गन्धाक्षत बिल्वपत्रं समर्पयामि शेषोपचारार्थे नमस्करोमि नमः शिवाय हरिः ओं मा भूर्भुवः स्वः आशुः शिशानो भृगवो न भीमो घनागणः शोभनश्चर्खणीनाम संक्रन्दनो निमिष एकवीरः शतपुंसेना अजयसा कवीन्द्रः संक्रन्दनेन निमिषेण जिष्णुना जुत्कारेण दुष्यवनेन जिष्णुना तदिन्द्रेण जयतञ्जुधो नर इकुहस्तेन विष्णा स इकुहस्तैः सनिखङ्गिर्विवशी शगुंसष्टासयुध इन्द्रो गणेन सगुं सोमपा बाहु सर्दुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्राम् अपवादमानः प्रभञ्जन् सेनाः प्रमिणो जुधा जयन्तस्माकमेद्यविता रथानाम् बलविद्यायस्तविरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अविवीरो अभिसत्वा सहोजा जैत्रमिन्द्रतवातिष्ठ गोवित गोत्रविदं गोविदं वज्रबाहुञ्जयन्तमजुप्रमणन्तमोजसा इमगुं सजाता अनुवीरयद्वमिन्द्रगुं सखायो अनुषुगुं रवद्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दशवनः पृतनाखाड्युष्माकगुंसेना अवतु प्रियसु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणाजन्यः पुर एतु सोमः देवसेनानां विभञ्जतीनां जयन्तीनां मरुतो जन्तुग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शरदौ ब्रह्म महामनसां भुवनच्यवानां घोघो देवानां जयतामुदस्थात ऊर्ध्वरिगयमकुन्नायुधानुसत्त्वना मामकानामनागुंसि उत्पुत्रहन्वाजिनान् वाजिनान् निदृथानां जयता जन्तुघोखाः अस्माकं वीरा उतरे भवन्तस्मामुदेवा अवता हवेकु अमीकाञ्चित्तं प्रतिलोभयन्ति गृहाणां नप्पवे परेहि अविप्रेहि निर्दहतुशोकैरन्धेन मित्रास्तमसा सचन्ताम् अवसृष्टा परावत सर्वे ब्रह्मसगुंसिते गच्छामित्रान् प्रपदस्वमामि गाङ्गञ्जनोक्षिकः प्रेता जयता नर इन्द्रो वः शर्म जक्षतु उग्रावः सन्तो वाहवो नादृख्या यथा सत असौजासेना मरुतः परेखामभ्यैति न ओजसा स्पर्धमानाताङ्गुहत तमसा प्रभृतेन जथामि अन्यो अन्यन्न जानन्न यत्रवाणाः सम्पतन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरदिभिः शर्म जक्षतु विश्वाः शर्म जक्षतु मर्माणि ते वर्मणा साधयामि सोमस्त्वा राजामृतेनानुगस्ताम उरोर्वरीयो वरुणस्ते कृणोतु यन्त्रं त्वानुदेवा वदन्तु हरिः ओं मा भूर्भुवः स्वः निर्माल्यं विसृज्य पुनश्च गन्धाक्षत बिल्वपत्रं समर्पयामि बेलपत्री बदल दीजिए हरिः ओं मा भूर्भुवः स्वः बिभ्राट् बृहतिवत् सौम्यं मध्वर्दतज्ञापदा भविहुतं बाधयूतो जो अविरचतत्मनः प्रजाः पुपोख पुरुधा विराजति उदुत्यञ्जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् जेनापावकचक्षसा भूर्ण्यन्तं जनामनुत्वं वरुण पश्यसि देव्यावधर्जुवागतगुं रथेन सूर्यत्वचा मध्वाजत्यगुं समञ्जाते तं प्रतथायं तेन शतरं देवानां तं प्रतथा पूर्वथा विश्वते मथा ज्येष्ठता तिम्बरिः कथं सुहृदं प्रतीचीनन् व्रजनन्दो हसे धुनिमा सञ्जयन्तमनुया सुव्रतसे अयं वेणुशोदयत कृष्णगर्भा ज्योतिर्जरायुरजसो विमाने इममवागुं सङ्गमे सूर्यशशिशुन्न विभ्रामति वीरिहन्ति चित्रं देवानामुदगाधनीकं चक्षुर्मृतस्य गुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्यात्मा जगतस्तस्तु खश्च आनैडा विवृधते सुषस्ति विश्वानरः सविता देव एतु अपि जताजुवानो मत्सथानो विश्वं जगद्त्वे मनीखा जददकृचित्रहन्नुदगा विसूर्य सर्वं तदिन्द्रते वसे
तरण विश्वदर्शितो ज्योतिष्कृतस्य सूर्य विश्वमा भासिरोचनम् तसूर्य सदेव त्वन्महित्वं मद्या क्रतोर्वी ततगुं संजवार जदेद युक्तरितः सदस्तादाद्रात्रि वा सतनुते सिमस्मै तन्मित्रस्य वरुणस्याविचक्षे सूर्यो रूपं गृणुते द्यो रूपस्ते अनन्तमन्यदृशदशपाजः कृष्णमन्यदृतः संभरन्ति वन्महामसि सूर्यबलादित्य महामसि महस्ते सतो महिमा पनसते धा देव महामसि वट्सूर्य सर्वसा महामसि सत्रादेव महामसि मन्ना देवानाम सूर्यः पुरोहितो विभुजो त्रिदाभ्यं श्रायन्तैव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमानौ ओजसा प्रतिभागन्नदीतिमाद्या देवा उदिता सूर्यसनिरगुंहसः विपरीता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तावदितिः सिन्धुः पृथिवी उदद्यौः वा कृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेना देवो जाति भुवनानि पश्यन् हरिः ओं भूर्भुवः स्वाहा निर्माल्यं विसृज्य पुनश्च गन्धाक्षत बिल्वपत्रं समर्पयामि शेषोपचारार्थे नमस्करोमि नमः शिवाय हरिः ओं मा भूर्भुवः स्वः नमस्ते रुद्रमन्यवतैखवे नमः बाहुभ्यां भूतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिशन्ताभिजागसीः जामिभुं गिरिसन्तहस्ते विवर्गस्तवे शिवाङ्गिरिद्रतां कुरुमा हि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षा वदामसि यदा नः सर्वमिज्जगदयक्ष्मगुं सुमना सताध्यवोचदधिवक्ता प्रथमो देव्यो विकका अहीश सर्वाम्यं वयं सर्वास जातु धान्यो धराचीः पराशुभ असौ जस्ताम्रो अरुणदम्रुः सुमङ्गलः जे चैन गुंरुद्रा वेदोसाः सहस्रो वैखागुंहेडैमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपादशन्नदिशन्नुदाहर्जः सदिष्टो विडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे यथो जेयसत्त्वानुहन्तेभ्यो करन् नमः प्रमुञ्जधन्वनसमुभयो राज्ञोर्जाम्बो याचते हस्तैकवः पराता भगवो भव विजयन्दनुः कपर्दिनो विशल्यो बाळवामुदने सन्दसजाय गवा पुरसनिकङ्गतिः जाते हेतिर्मीटुष्टमस्ते बभूवते धनुः तयास्मान् विशतसमक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् विडक्तुविश्वतः थो जयकुतस्तवार्यस्मन्निधेहि तम् आवतते धनुष्वगुं सहस्राक्षसते कुदे निशीधल्यानामुखा शिवो नासुमना भव नमस्ते आयुधाया नादताय तिष्ठव्यूभाभ्यामुदते नमो बाहुभ्यान्दवधन्वने मानो महान्तमुतमानोर्वकं मानो क्षन्तमुतमानुखितं मानो वरीः पितरं भूतमातरं मानः प्रियास्तन्वो रुद्ररीरिगः मानस्तोकेतनये मानयायिखि मानो गोकुमानो स्वेकुरीरिगः मानो वीरानुद्रभाम्नो बधीरेमन्तः सद्विद्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सर्पेञ्जराय दुःखीमधे पतीनां पतये नमो नमो हरिकेशायोपवीतिरे पुष्टानां पतये नमो नमो बबलुसाय व्याधिनेनानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथायिने क्षेत्राणां पतये नमो नमः सूताया हन्त्यै वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वार्ष्कृताय खदीनां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नम उच्चैर्घोघाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिनयाभ्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्ते नानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इगुदिमते तस्कराणां पतये नमो नमः श्रिकाजिभ्यो जिगागुंसद्भ्यो उष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्जतभ्यो विपृन्तानां पतये नमः नमो श्रीगिणे गिरिचराय गुलुञ्जानां पतये नमो नम इकुमभ्यो धन्वाय वृषभो नमो नम आतन्वानेभ्यः
प्रततदाने व्यचवो नमो नमो आयचभ्यो सदश्चवो नमो नमो विश्रेयभ्यो विदुश्चवो नमो नमः स्वपद्भ्यो जागदश्चवो नमो नमः शयानेभ्यासीनेभ्यचवो नमो नमस्तिभ्यो धावद्भ्यचवो नमो नमः सभाभ्यः सभापतिभ्यचवो नमो नमो स्वेभ्यो सपतिभ्यचवो नमो नमः आभ्यादिनीभ्यो विविध्यन्तिभ्यचवो नमो नमः गुणाविसगुङ्गतिभ्यचवो नमो नमो गणेभ्यो गणपतिभ्यचवो नमो नमो व्रातेभ्यो व्रातपतिभ्यचवो नमो नमो ग्रसेभ्यो ग्रसपतिभ्यचवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यचवो नमो नमः सेनाभ्यः सेनानिभ्यचवो नमो नमो रथेभ्यो रथेभ्यचवो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यचवो नमो नमो महद्भ्योर्वकेभ्यचवो नमः नमस्तक्षभ्यो रथगारेभ्यचवो नमो नमः कुलालेभ्यः कनिमारेभ्यचवो नमो नमो निगादेभ्यः पुञ्जिषेभ्यचवो नमो नमः स्वरभ्यो मृगयभ्यचवो नमो नमः स्वभ्यः स्वपतिभ्यचवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च सदधन्वने च नमो ग्रीषयाय च विपिष्टाय च नमो मीरुषवाय च होमते च नमो हर्षाय च वामनाय च नमो बृहते च वर्गीयते च नमो वृद्धाय च समृद्धे च नमो उग्राय च प्रथमाय च नमाथवे चाजिराय च नमः शीघ्राय च शीघ्राय च नमो ऊर्म्याय चापस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सौभ्याय च वसत्याय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नमो उर्वर्याय च कल्याय च नमो वन्याय च गच्छाय च नमः श्रवाय च प्रसर्वाय च नमः शूखेलाय च सुरथाय च नमः सूराय च भवेदिने च नमो विल्मिने च कवचने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च सुतसेनाय च नमो दुन्दुव्याय च हनन्याय च नमो दिष्टवे च प्रमृषाय च नमो निखङ्गिणे च गुरिमते च नमः तीक्ष्णे खवेजायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च मथ्याय च नमः काट्याय च नीव्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः ऊप्याय चावड्याय च नमो वीध्याय चादव्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्घ्याय चावर्घ्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमो ग्राय च भीमाय च नमो ग्रीवधाय च दूरे भदाय च नमो अन्ध्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः सस्याय च फेन्द्याय च नमः सिकत्याय च प्रभाज्याय च नमः किगुंसिलाय च झयणाय च नमः कपर्दिने च पुलस्तये च नमैरिण्याय च प्रपथ्याय च नमो वृज्याय च गोष्ठाय च नमस्तल्प्याय च गिरिजाय च नमो गिरिजाय च निवेक्ष्याय च नमः काट्याय च गवरिष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पागुंसभ्याय च रस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमोद्गुर्माणाय च विघ्नते च नमः खिदते च प्रखिदते च नमः इकोकृभ्यो धनुष्कृतवो नमो नमो वाह गिरिजेभ्यो देवानागुं हृदयेभ्यो नमो विचृमत्केभ्यो नमो विचलत्केभ्यो नमः आनिर्हतेभ्यः द्रापेयन्दसस्पते दरिद्रनीललोहिता आसां प्रजानां मेघां वसूनां मा वेर्मारोङ्मोचनः किञ्चना ममता इमानुद्राय तपसे कप्रदिने क्षयद्वीराय प्रवरामहे मतीः यथा समसद्विपदे चतुष्पदे विस्मं पुष्टं ग्रामे स्मन्ननातुरम् जाते रुद्रशिवा तनूः शिवा विश्वाहा भेखजी शिवा ऋतस भेखजी तया नो मृडजीवसे परिणो रुद्रसे त्रिवृक्तु प्रत्वेखसदुरमतिरघायोः अवस्थिरा भगवस्तनुक्तमीर्वस्तु कायतरयाय मृडमीरुष्टमसि भूनः सोमना भव परमे वृक्षयाय धन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागैः विगरिद्रविलोहित नमस्तेऽस्तु भगवः जास्ते सहस्रगुं हेतयोऽन्यसन्निपपन्तु ताः सहस्राणि सहस्रशो बाहुस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृतीय संज्ञाता सहस्राणि ये रुद्रादि भूम्यां महदेघागुं सहस्रयोजने वधन्वानि तन्मसि स्मिन्मत्तर्णवेन्द्रक्षे भवानि
तेखागुं सहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः सितिकण्ठादिवगुं रुद्रापसृताः तेखागुं सहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः सितिकण्ठाः सर्वादः क्षमाचराः तेखागुं सहस्रयोजने वदन्वानि तन्मसि जय वृक्षे कुशग्व्यञ्जरा नीलग्रीवा विलोहिताः ते खागुं सहस्रयोजने वदन्वानि तन्मसि जय भूतानामधिपतयो विशिखातः कपर्दिनः ते खागुं सहस्रयोजने वदन्वानि तन्मसि जय पदाम्पतिरक्षय आयुर्वृद जय पदाम्बरक्षय ऐलवृता आयुर्जुतः ते खागुं सहस्रयोजने वदन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रिकाहस्तानि खङ्गणः ते खागुं सहस्रयोजने वदन्वानि तन्मसि जैन्ये कुमुद्यन्ति पात्रे कुपिबतो जनान्न ते खागुं सहस्रयोजने वदन्वानि तन्मसि ययेतावन्तश भूयागुशशरुद्रावतस्तरः ते खागुं सहस्रयोजने वधन्वानि तन्मसि नमो श्रुतेभ्यो जे दिविजे खाम्बर्खमिकवः तेभ्यो दश प्राचीर्दशक्षणा दश प्रतीक्षीर्दशोर्धी चीर्दशोर्ध्वाः तेभ्यो नमो वसुतेनो बन्धु तेनो मृडयन्तु ते जन्दिघोजचरो द्वेषितमेघाञ्जं भेदद्वः नमो श्रुतेभ्यो यन्तरिक्षे ये खाम्बाधैकवः तेभ्यो दश प्राचीर्दक्षिणा दश प्रतीक्षीर्दशोर्धीचीर्दशोर्ध्वाः तेभ्यो नमो वस्तु तेनो बन्धु तेनो मृडयन्तु ते जन्दिघोजचरो द्वेषितमेघाञ्जं भेदद्मः नमो द्रुतेभ्यो ये पृथिव्यां ये खामन्नमिगवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोर्धीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते जन्दिक्वोजनो द्वेषितमेखान् जम्भे दत्वाः हरिः ॐ मा भूर्भुवः स्वः निर्माल्यं विसृज्य पुनश्च गन्धाक्षत बिल्वपत्रं समर्पयामि शेषोपचारार्थे नमस्करोमि नमः शिवाय हरिः ॐ मा भूर्भुवः स्वः भयगुं सोमव्रते तव मनस्तनूकुविवृतः प्रजावन्तः सचेमहि एकहते रुद्रभागः सहस्राम्बिकया तञ्जुगसस्वायैकहते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीवजवदीवन्द्रम्बकं जथानो वसस्कर्द्यथानः श्रेयसस्कर्द्यथानो व्यवसाय यात भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजम् सुखं मेघाय मेख्यै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनानितो मुक्षीयमामुतः एदते रुद्रावधन्तेन परो भूजवतोति हीयवतत धन्वापि नाकावसः प्रतिवासा अयगुं सन्नः शिवोतिः त्रायुघञ्जमदग्नेः कश्यपशत्रायुघं जद्देवी गुत्रायुघं तन्नुवस्तुत्रायुघं शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहि पुंसीः निवृतयाम्यायुघेनाध्याय प्रजननाय राजस्फूखाय सुप्रजास्वाय सुवीर्याय हरिः ॐ भूर्भुवः स्वः निर्माल्यं विसृज्य पुनश्च गन्धाक्षतबिल्वपत्रं समर्पयामि शेषोपचारार्थे नमस्करोमि नमः शिवाय हरिः ॐ भूर्भुवः स्वः उग्रश्च भीमश्च ध्वान्तश्च धुन्दश्च दा साश्वांश्चावियुगवाच विक्षिपः स्वाहा अग्निगुं हृदयेनासनिगुं हृदयाग्रेण पशुपतिं हृदयेन भवञ्जग्ना सर्वमतस्नाभ्यामीशानं मन्युनां महादेवमन्तः परश्वेनुग्रं देवं वनिष्ठुना वसिष्ठहनुः सिंहीनि गोष्याभ्याम् उग्रल्लोहितेन मित्रगुं सौवृत्तेन रुद्रं दौवृत्तेनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठदगुं रुद्रशान्तः पार्श्वं महादेवस्य चक्रस्य वृष्टुः पशुपतेः पुरी तथा लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचि स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नामभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा रीतसे स्वाहा आयवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा
संजासाय स्वाहा वियासाय स्वाहा ऊर्ध्यासाय स्वाहा शुचि स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यति स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृत्यै स्वाहा प्रायचित्यै स्वाहा वेगजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः गुं स्वाहा हरिः ओम भूर्भुवः स्वाहा निर्माल्यं विसृज्य पुनश्च गन्धाक्षत बिल्वपत्रं समर्पयामि शेषोपचारार्थे नमस्करोमि नमः शिवाय हरिः ओम भूर्भुवः स्वः वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसीतिश्च मे धीतिश्च मे कृतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जगनेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च म आधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे जदरे न कल्पन्ताम् ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थेनि च मे परुगुखि च मे शरीराणि च म आयुश्च मे जरा च मे जदरे न कल्पन्ताम् यैष्ठञ्च म आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे बरिमा च मे प्रतिमा च मे बर्खिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जतनेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महच्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिक्ष्यमाणं च मे सूक्तं च मे सुकृतं च मे जतनेन कल्पन्ताम् हृतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे दीवातु च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदीनं च मे जतनेन कल्पन्ताम् जन्ता च मे धरता च मे क्षेमश्च मे धृति च मे विश्वं च मे महच्च मे संविच्च मे ध्यात्रं च मे सुश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मे जतनेन कल्पन्ताम् मोषं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जतनेन कल्पन्ताम् ऊर्च मे सुनीता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्निश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च म ओद्भिद्यं च मे जतनेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे छिदं च मे नं च मे क्षुच्च मे जतनेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे शुगं च मे सुपथ्यं च मरिद्धं च मरिद्धिश्च मे कृपतं च मे कृपतिश्च मे मतिश्च मे सुमतिश्च मे जतनेन कल्पन्ताम् व्रीहयश्च मे जवाश्च मे माखाश्च मे तिराश्च मे मुद्गाश्च मे कल्वाश्च मे प्रियङ्गवच्च मे णवच्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जतनेन कल्पन्ताम्
अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वता च मे शिखता च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे शीशं च मे त्रपु च मे जद्रेन कल्पन्ताम् अग्निशम आपच मे वीरुधच्च म ओखधयश्च मे कृष्णपच्याश्च मे कृष्णपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जद्रेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इत्या च मे गतिश्च मे जदनेन कल्पन्ताम् अग्निशम इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे ऊखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जद्रेन कल्पन्ताम् मित्र च म इन्द्र च मे वरुण च म इन्द्र च मे धाता च म इन्द्र च मे त्वष्टा च म इन्द्र च मे मरुतश्च म इन्द्र च मे स्वे च मे देवा इन्द्र च मे जदनेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जदनेन कल्पन्ताम् अग्गुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे धीमतिश्च म उपागुंशुश्च मेऽन्तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिपस्थानश्च मे शुक्रश्च मे मन्थी च मे जदनेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे दध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्निश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्कैवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीव्रतश्च मे हारयोजनश्च मे जद्रेन कल्पन्ताम् सृचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिकवणे च मे ऊतभृच्च म आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे बभृतश्च मे स्वगाकारश्च मे जद्रेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे नीतिश्च मे दितिश्च मे द्यौश्च मेऽङ्गुलयः शक्वरयो दिशश्च मे जद्रेन कल्पन्ताम् वृतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्टिभ्रदरथन्तरे च मे जद्रेन कल्पन्ताम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशति च म एकविंशति च मे त्रयोविंशतिश्च मे त्रयोविंशति च मे पञ्चविंशति च मे पञ्चविंशति च मे सप्तविंशति च मे सप्तविंशति च मे नवविंशति च मे नवविंशति च म एकत्रिंशत् च म एकत्रिंशत् च मे त्रयस्त्रिंशत् च मे जद्रेन कल्पन्ताम् चतस्रश्च मे अष्टौ च मे अष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशति च मे विंशति च मे चतुर्विंशति च मे चतुर्विंशति च मे अष्टाविंशति च मे अष्टाविंशति च मे द्वात्रिंशत् च मे द्वात्रिंशत् च मे
कर्तृगुं सच्चामे कर्तृगुं सच्चामे चत्वारि गुं सच्चामे चत्वारि गुं सच्चामे चतुश्चत्वारि गुं सच्चामे चतुश्चत्वारि गुं सच्चामेष्टाचत्वारि गुं सच्चामे जद्रेण कल्पन्तां त्रयविश्च मे त्रयविच मे द्वितीयवाच मे द्वितीयो हि च मे पञ्चाविश्च मे पञ्चाविच मे त्रयवश्च मे त्रवसा च मे तुर्यवाच मे तुर्यो हि च मे जद्रेण कल्पन्तां पष्टवाच मे पष्टौ हि च म उक्षा च मे वसा च म निखवच्च मे वेहच्च मे निर्वांश्च मे धेनुश्च मे जद्रेण कल्पन्तां बाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वसवे स्वाहार्पतये स्वाहान्नेमुदाय वैरगुंशिनाय स्वाहा विनगुंशिन अन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्तेरान्मित्राय यजन्तासि जमन ऊर्जे त्वा वृष्टयित्वा प्रजानान् त्वाधिपत्याय आयुर्जद्रेण कल्पतां प्राणो जद्रेण कल्पतां चक्षुर्जद्रेण कल्पता गुं श्रोत्रं जद्रेण कल्पताम् वाग्जद्रेण कल्पतां मनो जद्रेण कल्पतामात्मा जद्रेण कल्पतां ब्रह्मा जद्रेण कल्पतां ज्योतिर्जद्रेण कल्पता गुं सर्जद्रेण कल्पतां पृष्ठं जद्रेण कल्पतां जज्ञो जद्रेण कल्पतां स्तोमश्च यजुश्च ऋक्षसामश्च बृहश्च रथन्तरञ्च स्वदेवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम भेट् स्वाहा हरि ओम मा भूर्भुवः स्वः निर्माल्यं विसृज्य पुनश्च गन्धाक्षत बिल्वपत्रं समर्पयामि शेषोपचारार्थे नमस्करोमि नमः शिवाय हरि ओम मा भूर्भुवः स्वः ऋचं वाचं प्रपद्ये मनो जजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सौजो वै प्राणापानौ जन्मे छिद्रं चक्षुको हृदयस्य मनसो वातितृणं बृहस्पतिर्मिद्दधातु सन्नो भवतु भुवनस्य यस्य पतिः भूर्भुवः स्वः कया नक्षत्राभूवदूती सदा वृतः सखा कया सचिष्टया वृता कस्वा सत्यो मदानामगुंहिष्टोमसन्धसः दृणाचिदारुजे वसु अविगुणः सखीनामविता जनितॄणां सतं भवास्यूतिभिः कया त्वन्य उक्त्याभिप्रमन्दसे वृखन्न कया स्तोत्रभ्य आवर इन्द्रो विश्वस्य राजति सन्नो अस्ति द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवर्त्वजमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवता गुं सन्नस्तपतु सूर्यः सन्नः कनिक्रदेवः पर्जन्यो अभिबर्हतु अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणा रातहव्या सन्न इन्द्रा पूखणा वाजसातौ समिन्द्रा सोमा सुविताय संयोः शन्नो देवीरविष्टय आवो भवन्तु पीतये संयोरभिस्रवन्तु नः स्योना पृथिविनो भवानिक्षरा निवेशनी यच्छानः सर्वसमृताः आपो हिष्ठावयो भुवस्तानूर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवोजसचयाय जिन्वथ आपो जन यथा जनः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते त्रिगुं अमा मित्रस्य चक्षुका सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुका सर्वाणि भूतानि समीक्षे मित्रचक्षुका समीक्षामहे
धृते द्रगुंहमाजोक्ते संदृशिजीव्या संजोक्ते संदृशिजीव्यासम्ब नमस्ते हर्षे शोचिके नमस्ते स्तर्चिकिन्योस्ते स्मत्तपन्तु हेतयः पावकोऽस्मभगुंसि वो भव नमस्ते यस्तु विद्यते नमस्ते यशनयत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अवयं कुरु शम्नः कुरु प्रजाभ्यो वयन्नः पशुभ्यः सुमित्रियानया बहुखदयः सन्तु नृतीया तस्मै सन्तु योऽस्मान् देशियं च वयं द्युग्मः चक्षकृते वहितं पुरस्तात् शुक्रमुख्यरथ पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रभवाम शरदः शतपदीनाः श्याम शरदः शतं भूयश शरदः शतात हरिः ओं मा भूर्भुवः स्वः निर्माल्यं विसृज्य पुनश्च गन्धाक्षत बिल्वपत्रं समर्पयामि शेषोपचारार्थे नमस्करोमि नमः शिवाय हरिः ओं मा भूर्भुवः स्वः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पयोऽधिगुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मय्यम्ब विष्णोरराणमसि विष्णोः तृप्तेस्थो विष्णोः शिवरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निदेवता वातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता नित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवते देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविक्रणाय नमो बलिविक्रणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः नमस्ते श्रुतरूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मा शिवो मेऽस्तु सदा शिवोम् ॐ शिवो नामासि स्वदितस्ते पिता नमस्ते स्तुवामाह्य पुंसीः निवृत्तयाम्यायुषेणाध्याय प्रजन्नाय राजस्पोगाय सुप्रजास्त्वाय सुवीर्याय विश्वानि देव सवितुर्दुरितानि पराशुभाजद्भद्रं तन्नाशुभाद्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वे खाम्बाये खवेदानागुं रसो यस्सां सर्वे खामैवेनमे तद्वेदानागुं रसेन विसिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु नमः पार्वतीपतये हर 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 महादेव। अब पूरा चढ़ा दो जो बचा हुआ है। सीधे हाथ में जल लेंगे, बोलेंगे कृतेनो तेनो अनेनो अनेनो रुद्राभिषेक रुद्राभिषेक कर्मणा कर्मणा श्री श्री भवानी शंकर भवानी शंकर नर्मदेश्वर नर्मदेश्वर महारुद्रः महा